ॐ शनि वज्र पंजर कवचम् ॐ अस्य श्री शनिश्चर कवच स्तोत्र मंत्रस्य कश्यप ऋषिः अनुष्टुप् छन्द शनैश्चरो देवता सीं शक्तिः सूं कीलकम् शनैश्चर पित्यर्थं जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी ग्रद्धस्थितस्त्रासकरो धनुष्मान् चतुर्भुजा सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः ब्रह्मोवाच शृणु सवमृषयः शरवे शनिपीडाहरं महापवचं शनिराजस्य शौर्येरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे शूरनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वै वश्वतः पातु मुखं मे भास्करः सदा कृष्णकण्ठस्तमे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षा पातु यमभ्राता उच्छिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटी तथा ऊरू ममान्तकः पातु यमो जानुयुग्म तथा आदौ मन्दगतिः पातु शरवाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि शरवाणि रक्षेन्मे सूर्यनन्दनः फलश्रुति इत्ते तत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा रोतो भवति सूर्यजः व्यये जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा फलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् तत्कवचं दिव्यं शौर्यैर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्म लग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः ॐ श्री ब्रह्माण्ड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचं सम्पूर्णम् ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः ॐ शनि वज्र पंजर कवचम् ॐ अस्य श्री शनिश्चर कवच स्तोत्र मंत्रस्य कश्यप ऋषिः अनुष्टुप् छन्द शनैश्चरो देवता सीं शक्तिः सूं कीलकम् शनैश्चर पित्यर्थं जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी ग्रद्धस्थितस्त्रासकरो धनुष्मान् चतुर्भुजा सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः ब्रह्मोवाच शृणु सवमृषयः शरवे शनिपीडाहरं महापवचं शनिराजस्य शौर्येरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे शूरनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वै वश्वतः पातु मुखं मे भास्करः सदा कृष्णकण्ठस्तमे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु
शुभप्रदः भक्षा पातु यमभ्राता उच्छिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटी तथा ऊरू ममान्तकः पातु यमो जानुयुग्म तथा आदौ मन्दगतिः पातु शरवाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि शरवाणि रक्षेन्मे सूर्यनन्दनः फलश्रुति इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा रोतो भवति सूर्यजः व्यये जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा फलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् तत्कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्म लग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। ॐ श्री ब्रह्माण्ड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचं सम्पूर्णम्। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शनि वज्र पंजर कवचम्। ॐ अस्य श्री शनिश्चर कवच स्तोत्र मंत्रस्य कश्यप ऋषिः अनुष्टुप् छन्द शनैश्चरो देवता सीं शक्तिः सूं कीलकम् शनैश्चर पित्यर्थं जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी ग्रद्धस्थितस्त्रासकरो धनुष्मान् चतुर्भुजा सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः ब्रह्मोवाच शृणु सवमृषयः शरवे शनिपीडाहरं महाकवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे शूरनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वै वश्वतः पातु मुखं मे भास्करः सदा कृष्णकण्ठस्तमे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः भक्षा पातु यमभ्राता उच्छिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटी तथा ऊरू ममान्तकः पातु यमो जानुयुग्म तथा आदौ मन्दगतिः पातु शरवाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि शरवाणि रक्षेन्मे सूर्यनन्दनः फलश्रुति इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा रोतो भवति सूर्यजः व्यये जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा फलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् तत्कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्म लग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः।
ओम श्री ब्रह्मांड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचम संपूर्णम्। ओम शं शनिश्चराय नमः। ओम शं शनिश्चराय नमः। ओम शं शनिश्चराय नमः। ओम शं शनिश्चराय नमः। ओम शनि वज्र पंजर कवचम ओमस्य श्री शनिश्चर कवच स्तोत्र मंत्रस्य कश्यप ऋषिः अनुष्टुप् छन्द शनैश्चरो देवता सीं शक्तिः सूं कीलकं शनैश्चर प्रीत्यर्थं जपे विनियोगः। नीलांबरो नीलवपुः किरीटी ग्रद्धस्थितस्त्रासकरो धनुष्मान् चतुर्भुजा सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मोवाच शृणु सवमृषयः शरवे शनिपीडाहरं महाकवचं शनिराजस्य शौर्येरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु बालं मे शूरनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वै वश्वतः पातु मुखं मे भास्करः सदा कृष्णकण्ठस्तमे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षा पातु यमभ्राता उच्छिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटी तथा ऊरू ममान्तकः पातु यमो जानुयुग्म तथा पादौ मन्दगतिः पातु शरवाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि शरवाणि रक्षेन्मे सूर्यनन्दनः। फलश्रुति इत्ते तत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा रोतो भवति सूर्यजः व्यये जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा फलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् तत्कवचं दिव्यं शौर्यैर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्म लग्न स्थितान् दोषान् सर्वान्नाशयते प्रभुः। ओम श्री ब्रह्मांड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचं संपूर्णम्। ओम शं शनिश्चराय नमः। ओम शं शनिश्चराय नमः। ओम शं शनिश्चराय नमः। ओम शं शनिश्चराय नमः। ओम शनि वज्र पंजर कवचम ओमस्य श्री शनिश्चर कवच स्तोत्र मंत्रस्य कश्यप ऋषिः अनुष्टुप् छन्द शनैश्चरो देवता सीं शक्तिः सूं कीलकं शनैश्चर प्रीत्यर्थं जपे विनियोगः। नीलांबरो नीलवपुः किरीटी ग्रद्धस्थितस्त्रासकरो धनुष्मान् चतुर्भुजा सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः। ब्रह्मोवाच शृणु सवमृषयः शरवे शनिपीडाहरं महाकवचं शनिराजस्य शौर्येरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्।
सौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे शूरनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासाम्बै वश्वतः पातु मुखं मे भास्करः सदा कृष्णकण्ठस्थ मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षा पातु यमभ्राता उच्छिं पात्वसितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटी तथा ऊरू ममान्तकः पातु यमो जानुयुग्म तथा आदौ मन्दगतिः पातु शरवाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि शरवाणि रक्षेन्मे सूर्यनन्दनः फलश्रुति इत्ते तत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा रोतो भवति सूर्यजः व्यये जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा फलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् तत्कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्म लग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः ॐ श्री ब्रह्माण्ड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचं सम्पूर्णम् ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः ॐ शनि वज्र पंजर कवचम् ॐ अस्य श्री शनिश्चर कवच स्तोत्र मंत्रस्य कश्यप ऋषिः अनुष्टुप् छन्द शनैश्चरो देवता सीं शक्तिः सूं कीलकं शनैश्चर पित्यर्थं जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्त्रासकरो धनुष्मान् चतुर्भुजा सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः ब्रह्मोवाच शृणु सवमृषयः शरवे शनिपीडाहरं महाकवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे शूरनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासाम्बै वश्वतः पातु मुखं मे भास्करः सदा कृष्णकण्ठस्थ मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षा पातु यमभ्राता उच्छिं पात्वसितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटी तथा ऊरू ममान्तकः पातु यमो जानुयुग्म तथा आदौ मन्दगतिः पातु शरवाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि शरवाणि रक्षेन्मे सूर्यनन्दनः फलश्रुति इत्ते तत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा रोतो भवति सूर्यजः व्यये जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा फलत्रस्तो गतो वापि सुप्रीतस्तु सदा
सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् तत्कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। ॐ श्री ब्रह्माण्ड पुराणे ब्रह्मनारद संवादे शनिवज्रपञ्जर कवचं सम्पूर्णम्। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शनिवज्रपञ्जर कवचम् ॐ अस्य श्री शनिश्चर कवच स्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्द शनैश्चरो देवता सीं शक्तिः सूं कीलकम् शनैश्चरपीत्यर्थं जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी ग्रद्धस्थितस्त्रासकरो धनुष्मान् चतुर्भुजा सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः। ब्रह्मोवाच शृणु सवमृषयः शरवे शनिपीडाहरं महाकवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु बालं मे शूरनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वै वश्वतः पातु मुखं मे भास्करः सदा कृष्णकण्ठस्तमे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षा पातु यमभ्राता उच्छिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटी तथा ऊरू ममान्तकः पातु यमो जानुयुग्म तथा आदौ मन्दगतिः पातु शरवाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि शरवाणि रक्षेन्मे सूर्यनन्दनः। फलश्रुति इत्ते तत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा रोतो भवति सूर्यजः व्यये जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा फलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् तत्कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। ॐ श्री ब्रह्माण्ड पुराणे ब्रह्मनारद संवादे शनिवज्रपञ्जर कवचं सम्पूर्णम्। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शनिवज्रपञ्जर कवचम् ॐ अस्य श्री शनिश्चर कवच स्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्द शनैश्चरो देवता सीं शक्तिः सूं कीलकं शनैश्चरपीत्यर्थं जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी ग्रद्धस्थितस्त्रासकरो धनुष्मान् चतुर्
चतुर्भुजा सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः ब्रह्मोवाच शृणु सवमृषयः शरवे शनिपीडाहरं कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु बालं मे शूरनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वै वश्वतः पातु मुखं मे भास्करः सदा कृष्णकण्ठस्तमे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षा पातु यमभ्राता उच्छिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटी तथा ऊरू ममान्तकः पातु यमो जानुयुग्म तथा आदौ मन्दगतिः पातु शरवाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि शरवाणि रक्षेन्मे सूर्यनन्दनः फलश्रुति इत्ते तत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा रोतो भवति सूर्यजः व्यये जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् तत्कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्म लग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः ॐ श्री ब्रह्माण्ड पुराणे ब्रह्मनारद संवादे शनिवज्रपञ्जर कवचं सम्पूर्णम् ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः शनिवज्रपञ्जरकवचम् ॐ श्री शनिश्चर कवच स्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्द शनैश्चरो देवता सीं शक्तिः सूं कीलकं शनैश्चरपीत्यर्थं जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्त्रासकरो धनुष्मान् चतुर्भुजा सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः ब्रह्मोवाच शृणु सवमृषयः शरवे शनिपीडाहरं कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु बालं मे शूरनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वै वश्वतः पातु मुखं मे भास्करः सदा कृष्णकण्ठस्तमे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षा पातु यमभ्राता उच्छिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटी तथा ऊरू ममान्तकः पातु यमो जानुयुग्म तथा आदौ मन्दगतिः पातु शरवाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि शरवाणि रक्षेन्मे सूर्यनन्दनः फलश्रुति इत्ते तत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा रोतो भवति सूर्यजः व्यये
जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् तत्कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्म लग्न स्थितान् दोषान् सर्वान्नाशयते प्रभुः। ओम श्री ब्रह्मांड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचम संपूर्णम्। ओम शं शनिश्चराय नमः। ओम शं शनिश्चराय नमः। ओम शं शनिश्चराय नमः। ओम शं शनिश्चराय नमः। ओम शनि वज्र पंजर कवचम ओमस्य श्री शनिश्चर कवच स्तोत्र मंत्रस्य कश्यप ऋषिः अनुष्टुप् छन्द शनैश्चरो देवता सीं शक्तिः सूं कीलकं शनैश्चर प्रीत्यर्थं जपे विनियोगः। नीलांबरो नीलवपुः किरीटी ग्रद्धस्थितस्त्रासकरो धनुष्मान् चतुर्भुजा सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः। ब्रह्मोवाच शृणु सवमृषयः शरवे शनिपीडाहरं महाकवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवता वासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे शूरनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वै वश्वतः पातु मुखं मे भास्करः सदा कृष्णकण्ठस्त मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षा पातु यमभ्राता उच्छिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटी तथा ऊरू ममान्तकः पातु यमो जानुयुग्म तथा आदौ मन्दगतिः पातु शरवाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि शरवाणि रक्षेन्मे सूर्यनन्दनः। फलश्रुति इत्ते तत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा रोतो भवति सूर्यजः व्यये जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् तत्कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्म लग्न स्थितान् दोषान् सर्वान्नाशयते प्रभुः। ओम श्री ब्रह्मांड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचं संपूर्णम्। ओम शं शनिश्चराय नमः। ओम शं शनिश्चराय नमः। ओम शं शनिश्चराय नमः। ओम शं शनिश्चराय नमः। ओम शनि वज्र पंजर कवचम ओमस्य श्री शनिश्चर कवच स्तोत्र मंत्रस्य कश्यप ऋषिः अनुष्टुप् छन्द शनैश्चरो देवता सीं शक्तिः सूं कीलकं शनैश्चर प्रीत्यर्थं जपे विनियोगः। नीलांबरो नीलवपुः किरीटी ग्रद्धस्थितस्त्रासकरो धनुष्मान्
चतुर्भुजा सूर्यसुतः प्रसन्नः सदा मम स्यात् वरदः प्रशान्तः ब्रह्मोवाच शृणु सवमृषयः शरवे शनिपीडाहरं महाकवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु बालं मे शूरनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वै वश्वतः पातु मुखं मे भास्करः सदा कृष्णकण्ठस्तमे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षा पातु यमभ्राता उच्छिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटी तथा ऊरू ममान्तकः पातु यमो जानुयुग्म तथा पादौ मन्दगतिः पातु शरवाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि शरवाणि रक्षेन्मे सूर्यनन्दनः फलश्रुति इत्ते तत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा रोतो भवति सूर्यजः व्यये जन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा फलत्रस्तो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् तत्कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान्नाशयते सदा जन्म लग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः ॐ श्री ब्रह्माण्ड पुराणे ब्रह्मनारद संवादे शनि वज्र पंजर कवचं सम्पूर्णम् ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः।